ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुख शान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुख शान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम्
कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरुधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरुधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छितकामार्थे
चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि
धन ऐश्वर्य प्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुख शान्तिदात्री धन धान्य प्रदायिनीं डमरू वाद्य प्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्य मंगल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्य प्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुख शान्तिदात्री धन धान्य प्रदायिनीं डमरू वाद्य प्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्य मंगल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्राम् वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनम् कमनीयां लावण्यां मृणालां चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्य प्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुख शान्तिदात्री धन धान्य प्रदायिनीं डमरू वाद्य प्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्य मंगल त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ॐ मा महागौरी देवी स्तोत्रम् वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखराम् सिंहारूढा चतुर्भुजा महागौरी यशस्विनीम् पूर्णेन्दुनिभां गौरी
सोमचक्रस्थिताम् अष्टमम् महागौरी त्रिनेत्राम् वराभीतिकराम् त्रिशूलडमरूधराम् महागौरी भजेम पटाम्बरपरिधानाम् मृदुहास्या नानालङ्कारभूषिताम् मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डिताम् प्रफुल्लवदना पल्लवाधराम् कान्तकपोलाम् त्रैलोक्यमोहनम् कमनीयाम् लावण्याम् मृणालाम् चन्दन गन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वम् हि धन ऐश्वर्यप्रदायिनीम् ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनधान्यप्रदायिनीम् डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गल त्वम् हि तापत्रयहारिणीम् वददम् चैतन्यमयी महागौरी प्रणमाम्यहम्।